గోవింద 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 कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गिग्गस्वित् स्विदासीत् आसीत् पूर्वचित्तिः पूर्वचित्तिः किम् पूर्वचित्तिरिति पूर्वाचित्तिः किग्गस्वित् स्विदासीत् आसीत् बृहत् बृहद्वयः वय इति वयः किग्गस्वित् स्विदासीत् आसीत् पिशङ्गिला पिशङ्गिला किम् किग्गस्वित् स्विदासीत् आसीत् पिलिप्पिला पिलिप्पिलेति पिलिप्पिला गौरासीत् आसीत् पूर्वचित्तिः पूर्वचित्तिरश्वः पूर्वचित्तिरिति पूर्वाचित्तिः अश्व आसीत् आसीत् बृहत् बृहद्वयः वय इति वयः रात्रिरासीत् आसीत् पिशङ्गिला पिशङ्गिलाभिः अभिरासीत् आसीत् पिलिप्पिला पिलिप्पिलेति पिलिप्पिला कस्वित् स्विदेकाकी एकाकी चरति चरति कः उस्वित् स्विज्जायते जायते पुनः पुनरिति पुनः किग्गस्वित् स्विद्धिमस्य हिमस्य भेषजम् भेषजम् किम् किग्गस्वित् स्विदावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् सूर्य एकाकी एकाकी चरति चरति चन्द्रमा चन्द्रमा जायते जायते पुनः पुनरिति पुनः अग्निर्हिमस्य हिमस्य भेषजम् भेषजम् भूमिः भूमिरावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् पृच्छामि त्वापरम् परमन्तम् अन्तम् पृथिव्याः पृथिव्याः पृच्छामि पृच्छामि त्वा भुवनस्य भुवनस्य नाभिम् नाभिमिति नाभिम् पृच्छामि त्वा वृष्णः वृष्णो अश्वस्य अश्वस्य रेतः रेतः पृच्छामि पृच्छामि वाजः वाजः परमम् परमम् व्योम व्योमे दिवि ओम वेदिमाहुः आहुः परम् परमन्तम् अन्तम् पृथिव्याः पृथिव्या यज्ञम् यज्ञमाहुः आहुर्भुवनस्य भुवनस्य नाभिम् नाभिमिति नाभिम् सोममाहुः आहुर्वृष्णः वृष्णो अश्वस्य अश्वस्य रेतः रेतो ब्रह्म ब्रह्मैव एव वाजः वाजः परमम् परमम् व्योम व्योमे दिवि ओम अम्बे अम्बाली अम्बाल्यम्बिके अम्बिकेना नमा मानयति नयति कः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः सुभगे काम्बीलवासिनी सुभग इति सुभगे काम्बीलवासिनी सुभगे काम्बीलवासिनी काम्बीलवासिनी
सुवर्गे लोके सुवर्ग इति सुवहागे लोके प्रोन्वाथाम् ऊर्न्वाथामित्यूर्न्वाथाम् अहमजानि अजानि गर्भधम् गर्भधमा गर्भधमिति गर्भधम् त्वमजासि अजासि गर्भधम् गर्भधमिति गर्भधम् तौ सह चतुरः पदः प्रसारयावहै सारयावः इति सारयावहै वृषावाम् वागोरेतोधाः रेतोधा रेतः रेतोधा इति रेतः धाः रेतो दधातु दधातूत् उत्सख्योः सख्योर्घृतम् घृतम् धेहि धेह्यञ्जिम् अञ्जिमुदञ्जिम् उदञ्जिमनु उदञ्जिमित्युत् अञ्जिम् अन्वज अजेत्यज यस्त्रीणाम् जीवभोजनः जीवभोजनो यः जीवभोजन इति जीवभोजनः आसाम् बिलधावनः बिलधावन इति बिलधावनः प्रियस्त्रीणाम् स्त्रीणामपीच्यः अपीच्य इत्यपीच्यः य आसाम् कृष्णे लक्ष्मणि सर्दिगृदिम् परावधीति परा अवधीत् अम्बे अम्बाल्यम्बिकेन यभतिकः कश्चन चनेति चन ऊर्ध्यश्वकः अश्वक इत्यश्वकः ऊर्ध्वामेनाम् एनामुत् उच्छ्रयतात् श्रयतात् वेणुभारम् गिरौ वेणुभारमिति वेणुभारम् गिराविव इवेतीव अस्या मध्यमेधताम् एधतागुं शीते वाते पुनन्निव इवेतीव अम्बे अम्बाल्यम्बिकेन यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः यद्धरिणी हरिणी यवमत्ति अत्तिना न पुष्टम् पशुमन्यते मन्यत इति मन्यते शूद्रायत् यदर्यजाला अर्यजालेत्यर्यजारा न पोषाय धनायतीति धनायति अम्बे अम्बाल्यम्बिकेन यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः यका शकुन्तिकाहलम् आहलमित्याहलम् इति सर्पतीति आहतम् गभे आहतमित्याहतम् गभे पसोनि जल्गुलीति धानिकेति धानिका अम्बे अम्बाल्यम्बिकेन यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः
माता च ते पिता पिता च ते अग्रम् वृक्षस्य रोहतः रोहत इति रोहतः प्रसुलामि सुलामीति इति ते पिता पिता गभे मुष्टिमतगूंसयत् अतगूंसयदित्यतगूंसयत् दधिक्रावुण्णो अकारिषम् दधिक्रावुण्ण इति दधिक्रावुण्णः अकारिषम् जिष्णोरश्वस्य वाजिनः वाजिन इति वाजिनः सुरभिनः नो मुखाकरत् प्रणः न आयुगुंसि तारिषदिति तारिषद् आपो हि हिष्ठा स्थामयो भुवः मयो भुवस्ताः मयो भुव इति मयः भुवः तानः न ऊर्जे दधातनेति दधातना महेरणाय चक्षसे चक्षस इति चक्षसे यो वः शिवतमो रसः शिवतम इति शिवतमः रसस्तस्य भाजयतेह इह नः न इति नः उषतीरिव इव मातरः मातर इति मातरः तस्मा गमामवः वो यस्य क्षयाय जिन्वथेति जिन्वथ आपो जनयथा च नः न इति नः भूर्भुवः भुवः सुवर्वसवः वसवस्त्वा अंजन्तु गायत्रेण छन्दसा रुद्रास्वा अंजन्तु त्रैष्टुभेन छन्दसादित्याः आदित्यास्वा अंजन्तु जागतेन छन्दसा यद्वातः वातो अपो अगमदिन्द्रस्य तनुवम् प्रियामिति प्रियाम् एतद्गुस्तोतः स्तोतरेतेन पथा पुनरश्वम् अश्वमा आवर्तयासि नः न इति नः लावी शाली यशो मम इति मम गव्याय एतद्देवाः देवा अन्नमत्ता एतदन्नम् अद्धि प्रजापते इति प्रजापते युञ्जन्ति ब्रध्नमरुषम् चरन्तम् परितस्थुषः तस्थुष इति तस्थुषः रोचन्ते रोचना दिवि युञ्जन्त्यस्य अस्य काम्या हरि विवक्षसा हरि विवक्षसा रथे
विपक्षसे दिवि पक्षसा रथ इति रथे शोना धृष्णु धृष्णु नृवाहसा धृष्णु इति धृष्णु नृवाहसेति नृवाहसा केतुं कृण्वन् कृण्वन्न केतवे अकेतवे पेशः पेशो मर्याः मर्या अपेशसे अपेशस इत्यपेशसे समुषद्भिः उषद्भिरजायथाः उषद्भिरित्युषद्भिः अजायथा इत्यजायथाः प्राणाय स्वाहा प्राणायेति प्राणाय स्वाहा व्यानाय व्यानाय स्वाहा व्यानायेति विअनाय स्वाहा पानाय अपानाय स्वाहा अपानायेत्यपानाय स्वाहा स्नावभ्यः स्नावभ्यः स्वाहा स्नावभ्य इति स्नावभ्यः स्वाहा सन्तानेभ्यः सन्तानेभ्यः स्वाहा सन्तानेभ्य इति सन्तानेभ्यः स्वाहा परिसन्तानेभ्यः परिसन्तानेभ्यः स्वाहा परिसन्तानेभ्य इति परिसन्तानेभ्यः स्वाहा पर्वभ्यः पर्वभ्यः स्वाहा पर्वभ्य इति पर्वभ्यः स्वाहा सन्धानेभ्यः सन्धानेभ्यः स्वाहा सन्धानेभ्य इति सन्धानेभ्यः स्वाहा शरीरेभ्यः शरीरेभ्यः स्वाहा स्वाहा यज्ञाय यज्ञाय स्वाहा स्वाहा दक्षिणाभ्यः दक्षिणाभ्यः स्वाहा स्वाहा सुवर्गाय सुवर्गाय स्वाहा सुवर्गायेति सुवर्गाय स्वाहा लोकाय लोकाय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा सिताय स्वाहा स्वाहा सिताय असिताय स्वाहा स्वाहाभिहिताय अभिहिताय स्वाहा अभिहितायेत्यभिहिताय स्वाहानभिहिताय अनभिहिताय स्वाहा अनभिहितायेत्यनभिहिताय स्वाहा युक्ताय युक्ताय स्वाहा स्वाहा युक्ताय अयुक्ताय स्वाहा स्वाहा सुयुक्ताय सुयुक्ताय स्वाहा सुयुक्तायेति सुयुक्ताय स्वाहोद्युक्ताय उद्युक्ताय स्वाहा उद्युक्तायेत्युद्युक्ताय स्वाहा विमुक्ताय विमुक्ताय स्वाहा विमुक्तायेति विमुक्ताय स्वाहा प्रमुक्ताय प्रमुक्ताय स्वाहा प्रमुक्तायेति प्रमुक्ताय स्वाहा वञ्चते वञ्चते स्वाहा स्वाहा परिवञ्चते परिवञ्चते स्वाहा परिवञ्चत इति परिवञ्चते स्वाहा यते संवञ्चते स्वाहा संवञ्चत इति संवञ्चते स्वाहा अनुवञ्चते अनुवञ्चते स्वाहा अनुवञ्चत इत्यनुवञ्चते स्वाहोद्वञ्चते उद्वञ्चते स्वाहा उद्वञ्चत इत्युद्वञ्चते स्वाहा यते यते स्वाहा स्वाहा धावते धावते स्वाहा स्वाहा तिष्ठते तिष्ठते स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा गावो वै वा एतद् एतत् सत्रम् सत्रमासता आसता शृङ्गाः अशृङ्गाः सतीः सती शृङ्गानि
शृङ्गानिनः नो जायन्तै जायन्ता इति कामेन कामेन तासां दशमासाः मासा निषण्णाः निषण्णा आसन् निषण्णा इति निसन्नाः आसन्नथ अथ शृङ्गानि शृङ्गान्यजायन्त अजायन्त ताः ता उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इत्यथ अथ यासान्न नाजायन्त अजायन्त ताः ताः संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्त्वोद् उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इति यासाञ्च चाजायन्त अजायन्त यासाञ्च च नताः ता उभयैरुत् उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इति गोसत्रम् वै गोसत्रमिति गोसत्रम् वै संवत्सरः संवत्सरो ये संवत्सर इति संवत्सरः य एवं विद्वागुंसः संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्त्युध्रुवन्ति उपयन्तीत्युपायन्ति रुध्रुवन्त्येव तस्मात् तु परा वारिषिकौ मासौ पर्त्वा चरति सत्राभिजितगुंहि सत्राभिजितमिति सत्रा अभिजितम् अस्यै तस्मात् संवत्सरसदो यत् संवत्सरसद इति संवत्सरसदः यत्किं किञ्च गृहे क्रियते तदाप्तमवरुद्धमभिजितम् अवरुद्धमित्यवरुद्धम् अभिजितम् क्रियते अभिजितमित्यभिजितम् क्रियते समुद्रम् वै वा एते प्लवन्ते ये संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्ति यः उपयन्तीत्युपायन्ति यो वै समुद्रस्य पारन्न न पश्यति न वै सः सततः तत उदेति एति संवत्सरो वै संवत्सर इति संवत्सरः वै समुद्रस्तस्य तस्यैतत् पारयत् यदतिरात्रौ ये अतिरात्रा विद्यति रात्रौ य एवं विद्वागुंसः संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्त्यनार्ताः उपयन्तीत्युपायन्ति अनार्ता एवोदृजम् गच्छन्ति उदृजमित्युदृजम् गच्छन्तीयम् वै पूर्वोऽतिरात्रः अतिरात्र इत्यतिरात्रः असावुत्तरः उत्तरो मनः उत्तर इत्युत्तरः मनः पूर्वो वागुत्तरः उत्तरः प्राणः उत्तर इत्युत्तरः प्राणः
प्राण इति प्राणः पूर्वोपानः अपान उत्तरः अपान इत्यपानः उत्तरः प्ररोधनम् उत्तर इत्युत्तरः प्ररोधनम् पूर्वः प्ररोधनमिति प्रारोधनम् पूर्व उदयनम् उदयनमुत्तरः उदयनमित्युदयनम् उत्तरो ज्योतिष्टोमः उत्तर इत्युत्तरः ज्योतिष्टोमो वैश्वानरः ज्योतिष्टोम इति ज्योतिः स्तोमः वैश्वानरोऽतिरात्रः अतिरात्रो भवति अतिरात्र इत्यतिरात्रः भवति ज्योतिः ज्योतिरेव एव पुरस्तात् पुरस्तात् दधते दधते सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्यानुख्यात्यै अनुख्यात्यै चतुर्विंशः अनुख्यात्या इत्यनुख्यात्यै चतुर्विंशः प्रायणीयः चतुर्विंश इति चतुर्विंशः प्रायणीयो भवति प्रायणीय इति प्रायणीयः भवति चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः पर्यन्तः संवत्सर इति संवत्सरः पर्यन्त एव पर्यन्त इति प्रायन्तः एव संवत्सरे संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतितिष्ठन्ति तिष्ठन्ति तस्य तस्य त्रीणि त्रीणि च शतानि शतानि षष्टिः षष्टिश्च स्तोत्रीयाः स्तोत्रीयास्तावतीः तावतीः संवत्सरस्य संवत्सरस्य रात्रयः संवत्सरस्येति संवत्सरस्य रात्रय उभे उभे एव उभे इत्युभे एव संवत्सरस्य संवत्सरस्य रूपे संवत्सरस्येति संवत्सरस्य रूपे आप्नुवन्ति रूपे इति रूपे आप्नुवन्ति ते सर्गस्थित्यै सर्गस्थित्या अरिष्यै सर्गस्थित्या इति संस्थित्यै अरिष्ट्या उत्तरैः उत्तरैरहोभिः उत्तरैरित्युत्तरैः अहोभिश्चरन्ति अहोभिरित्यहभिः चरन्ति षडहाः षडः भवन्ति षडः इति षड् अहाः भवन्ति षड् षड्वै वा ऋतवः ऋतवः संवत्सरः संवत्सर ऋतुषु संवत्सर इति संवत्सरः ऋतुष्वेव एव संवत्सरे संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतितिष्ठन्ति तिष्ठन्ति गौः गौश्च चायुः आयुश्च मध्यतः मध्यतस्तोमौ स्तोमौ भवतः भवतः संवत्सरस्य संवत्सरस्यैव संवत्सरस्येति संवत्सरस्य एव तत् तन्मिथुनम् मिथुनम् मध्यतः मध्यतो दधति दधति प्रजननाय प्रजननाय ज्योतिः प्रजननायेति प्रजननाय ज्योतिरखिलः अभितो भवति भवति विमोचनम् विमोचनमेव विमोचनमिति विमोचनम् एव तत् तच्छन्दागुंसि छन्दागस्येव एव तत् तद्विमोकम् विमोकयन्ति विमोकमिति विमोकम् यन्त्यथो अथो उभयतो ज्योतिषा अथो इत्यथो उभयतो ज्योतिषैव उभयतो ज्योतिषेत्युभयतः ज्योतिषा एव षडहेन षडहेन सुवर्गम् षडहेनेति षड् अहेन
सुवर्गम् लोकम् स्वर्गमिति सुवहागम् लोकं यन्ति यन्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्त्यासते आसते केन केन यन्ति यन्तीति इति देवयानेन देवयानेन पथा देवयानेनेति देवयानेन पथेति इति ब्रूयात् ब्रूयाच्छन्दागुंसि छन्दागुंसि वै वै देवयानः देवयानः पन्थाः देवयान इति देवयानः पन्था गायत्री गायत्री त्रिष्टुप् त्रिष्टुप् जगति जगति ज्योतिः ज्योतिर्वै वै गायत्री गायत्री गौः गौस्त्रिष्टुप् त्रिष्टुपायुः आयुर्जगति जगति यत् यदेते एते स्तोमाः स्तोमा भवन्ति भवन्ति देवयानेन देवयानेनैव देवयानेनेति देवयानेन एव तत्पथा पथा यन्ति यन्ति समानम् समानगुं साम साम भवति भवति देवलोकः देवलोको वै देवलोक इति देवलोकः वै साम साम देवलोकात् देवलोकादेव देवलोकादिति देवलोकात् एव न यन्ति यन्त्यन्या अन्याः अन्या अन्या ऋतः अन्या अन्या इत्यन्याः अन्याः ऋतो भवन्ति भवन्ति मनुष्यलोकः मनुष्यलोको वै मनुष्यलोक इति मनुष्यलोकः वा ऋतः ऋतो मनुष्यलोकात् मनुष्यलोकादेव मनुष्यलोकादिति मनुष्यलोकात् एवान्यमन्यम् अन्यमन्यम् देवलोकम् अन्यमन्यमित्यन्यम् अन्यम् देवलोकमभ्यारोहन्तः देवलोकमिति देवलोकम् अभ्यारोहन्तो यन्ति अभ्यारोहन्त इत्यभि आरोहन्तः यन्त्यभिवर्तः अभिवर्तो ब्रह्मसामम् अभिवर्त इत्यभिवर्तः ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्यानुवृत्त्यै अभिवृत्त्या अभिजित् अभिवृत्त्या इत्यभिवृत्त्यै अभिजित् भवति अभिजिदित्यभिजित् भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्याभिजित्यै अभिजित्यै विश्वजित् अभिजित्या इत्यभिजित्यै विश्वजित् भवति विश्वजिदिति विश्वजित् भवति विश्वस्य विश्वस्य जित्यै जित्यै मासि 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 पृष्ठानि मासि मासीति मासि मासि पृष्ठान्युप उपयन्ति यन्ति मासि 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 मास्यति ग्राह्याः मासि मासीति मासि मासि अधिग्राह्या गृह्यन्ते अधिग्राह्या इत्यधिग्राह्याः गृह्यन्ते मासि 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 मास्येव मासि मासीति मासि मासि एव वीर्यम् वीर्यम् दधति दधति मासाम् मासाम् प्रतिष्ठित्यै प्रतिष्ठित्या उपरिष्टात् प्रतिष्ठित्या इति प्रतिष्ठित्यै उपरिष्टान् मासाम् मासाम् पृष्ठानि पृष्ठान्युप उपयन्ति यन्ति तस्मात् तस्मादुपरिष्टात् उपरिष्टादोषधयः ओषधयः फलम् फलम् गृह्णन्ति गृह्णन्तीति गृह्णन्ति गावो वै गा एतत् एतत् सत्रम्
सत्रमासत आसता शृङ्गाः अशृङ्गाः सतीः सतीः शृङ्गानि शृङ्गानि शिशासन्तीः शिशासन्तीस्तासाम् तासाम् दश दशमासाः मासा निषण्णाः निषण्णा आसन् निषण्णा इति निसन्नाः आसन्नथ अथ शृङ्गानि शृङ्गान्यजायन्त अजायन्तताः ता अब्रुवन् अब्रुवन्नरात्स्म अरात्स्मोत् उत्तिष्ठाम तिष्ठामाव अवतम् तम् कामम् काममरुत्स्महि अरुत्स्महि येन येन कामेन कामेन न्यषदाम न्यषदामेति न्यषदामेति नि असदाम इति तासाम् तासामु उतु त्वयि वा अब्रुवन् अब्रुवन्नर्थाः अर्था वा यावतीः यावतीर्वा आसामहै आसामहा एव एवेमौ इमौ द्वादशौ द्वादशौ मासौ मासौ संवत्सरम् संवत्सरगु सम्पाद्य संवत्सरमिति संवत्सरम् सम्पाद्योत् सम्पाद्येति सम्पाद्य उत्तिष्ठाम तिष्ठामेति इति तासाम् तासाम् द्वादशे द्वादशे मासि मासि शृङ्गानि शृङ्गानि प्रावर्तन्त अवर्तन्त श्रद्धया श्रद्धया वा श्रद्धयेति श्रद्धया वा श्रद्धया अश्रद्धया वा अश्रद्धयेत्यश्रद्धया वा ताः ता इमाः इमायाः यास्तु पराः तूपरा उभय्यः उभय्यो वा वावताः तार्ध्रुवन् आर्ध्रुवनुयाः याश्च शृङ्गानि शृङ्गान्यसन्वन् असन्वनुयाः याश्च चोर्जम् ऊर्जमवारुन्धत अवारुन्धतर्ध्नोति अवारुन्धतेत्यवा अरुन्धत रुध्नोति दशसु दशसु मासु दशस्विति दशसु मासु उत्तिष्ठन् उत्तिष्ठन् रुध्नोति उत्तिष्ठन्नित्युत्तिष्ठन् रुध्नोति द्वादशसु द्वादशसु यः द्वादशस्विति द्वादशसु य एवम् एवम् वेद वेद पदेन पदेन खलु खलु वै वा एते एते यन्ति यन्ति विन्दति विन्दति खलु खलु वै वै पदेन पदेन यन् यन्तत् तद्वै वा एतत् एतद्रुद्धम् रुद्धमयनम् अयनम् तस्मात् तस्मादेतत् एतद्गोसनि गोसनीति गोसनी प्रथमे मासि मासि पृष्ठानि पृष्ठान्युप उपयन्ति यन्ति मध्यमे मध्यम उपयन्ति यन्त्युत्तमे उत्तम उत्तम इत्युत्तमे उपयन्ति यन्ति तत् तदाहुः आहुर्याम् याम् वै मैत्रिः त्रिरेकस्य एकस्याह्नः अह्न उपसीदन्ति उपसीदन्ति दह्रम् उपसीदन्तीत्युपसीदन्ति दह्रम् वै वै सा सावराभ्याम् अपराभ्याम् दोहाभ्याम् दोहाभ्याम् दुहे दुहेथा अथ कुतः कुतः सा साधोक्ष्यते धोक्ष्यते याम् याम् द्वादश द्वादश कृत्वः
त्व उपसीदन्ति उपसीदन्तीति उपसीदन्तीत्युपसीदन्ति इति संवत्सरम् संवत्सरगो सम्पाद्य संवत्सरमिति संवत्सरम् सम्पाद्योत्तमे सम्पाद्येति सम्पाद्य उत्तमे मासि उत्तम इत्युत्तमे मासि सकृत् सकृत् पृष्ठानि पृष्ठान्युप उपेयुः इयुस्तत् तद्यजमानाः यजमाना यज्ञम् यज्ञम् पशून् पशूनव अवरुन्धते रुन्धते समुद्रम् समुद्रम् वै वा एते एतेन वारम् अनवारमपारम् अपारम् प्रप्लवन्ते प्लवन्ते ये संवत्सरम् संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्ति यत् उपयन्तीत्युपयन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे अन्वर्जेयुः बृहद्रथन्तरे इति बृहद् रथन्तरे अन्वर्जेयुर्यथा अन्वर्जेयुरित्यनु अर्जेयुः यथा मध्ये मध्ये समुद्रस्य समुद्रस्य प्लवम् प्लवमन्वर्जेयुः अन्वर्जेयुस्तादृक् अन्वर्जेयुरित्यनु अर्जेयुः तादृक् तदनुत्सर्गम् अनुत्सर्गम् बृहद्रथन्तराभ्याम् अनुत्सर्गमित्यनुदो सर्गम् बृहद्रथन्तराभ्यामित्वा बृहद्रथन्तराभ्यामिति बृहद् रथन्तराभ्याम् इत्वा प्रतिष्ठाम् प्रतिष्ठाम् गच्छन्ति प्रतिष्ठामिति प्रतिष्ठाम् गच्छन्ति सर्वेभ्यः सर्वेभ्यो वै वै कामेभ्यः कामेभ्यः सन्धिः सन्धिर्दुहे सन्धिरिति सन्धिः दुहे तत् तद्यजमानाः यजमानाः सर्वान् सर्वान् कामान् कामानव अवरुन्धते रुन्धत इति रुन्धते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।